रसतत्त्वस्य मनोवैज्ञानिक दृष्ट्या परामर्शमहम् अत्र करिष्ये। रसात् विना किमपि न प्रवर्तते इति तु भरतमुनिना उक्तम्। रस एव मूलम्, बीजरूपेणापि रस एव वर्तते। कवेश्चेतनायां कविमानसे रसः वर्तते, कविसंविति रसः वर्तते, तत एव असौ सर्जनायां प्रवर्तते। अतएव सर्जनाया या मूलभूता प्रेरणा वर्तते, शिक्षा वर्तते, स्रष्टुम् इच्छाया वर्तते, सैव रसरूपेण वस्तुतः वर्तते, रसस्य सैव मूलं वर्तते इति अभिनवगुप्तेन कथितं। शैवशास्त्रमर्मज्ञेन मनस्तत्त्वविशारदेन आचार्यवर्येण अभिनवगुप्तेन सैव संवित् परमार्थतो रसः, रसश्च कविगतः संविद् रूपः, सैव संवित् परमार्थतो रसः। या संविद् रूपिणी या चेतना वर्तते, प्रेरयित्री या वर्तते, सैव वस्तुतः रसः वर्तते। अन्यत् सर्वं तस्याः विजृम्भितं वर्तते। रसस्य ये भेदाः, या रचना, येषु अत्यन्तमेव मनोहारिणी भावानाम् अभिव्यक्तिर्जायते, तस्याः संविदा एव एतानि रूपाणि भवन्ति। सा च संवित् काम इति शब्देन ऋग्वेदे प्रतिपादिता। कामस्तदग्रे समवर्तताधि मनसो रेतः प्रथमं यदासीत् इति तैः उक्तं नासदीये सूक्ते। तो आद्यं यद् वर्तते स्वरूपं, सृष्टे अनादिकालादेव, सृष्टे प्रारम्भादेव काम इति कश्चन विकारः मनुष्यस्य चेतनायां वर्तते। स एव विकारः आदौ प्रादुर्भूतः, तस्या एव एकं रूपं वर्तते रसः। यतो हि आनन्दवाहिनी सा चेतना वर्तते। काम इति पदस्य तत्र अत्यन्तमेव व्यापका विवृत्तिर्वर्तते अस्मत् परम्परायाम्। इदं तु वस्तुतः मूलभूतम् अयं मूलभूतः विचारः वर्तते। अभिनवगुप्तेन संवित् प्रतिपादनं कृतं। तत्र तेन उक्तं यत् ये जन्मजाताः संस्काराः भवन्ति त एव स्थायित्वेन परिणमन्ते। जातमात्रे वै जन्तु यद्भिः संविद्भिः परितो भवति। एतेषामेव नव स्थायी भावानां कथं स्थायित्वम्? ऊनपञ्चाशत् भावाः प्रकीर्तिताः, तो तेषाम् अन्येषाम् ऊनपञ्चाशत् भावानां स्थायित्वं कथं न प्रोक्तम् इति विचारं कुर्वन् अभिनवगुप्तेन कथितं यत् एताः संविद् रूपाः सन्ति। एते भावाः संविद् रूपाः सन्ति। और जातमात्रः कश्चन प्राणी एताभिः संविद्भिः परितो भवति, तस्य चेतना एताभिः संविद्भिः व्याप्ता भवति इति तेन कथितम्। अत्रैव मनोविज्ञानस्य मनस्तत्त्वस्य च गहनावबोधो विश्रान्तो वर्तते। यतो हि आधुनिके मनोविज्ञाने अपि संस्काराः मनुष्यस्य चेतनायां तिष्ठन्ति, तैव अवचेतनस्य निर्माणं कुर्वन्ति इति मनोवैज्ञानिकाः कथयन्ति। ट्रेस् इति कथ्यते। मनोविज्ञाने ट्रेस् इति संस्कारस्य कृते यत् पदार्थस्य, ट्रेस् पदार्थस्य प्रतिपादनं क्रियते, तत्तु जेम्स् मैक्लीलैंड, जेफ्री एल्मन् इति एताभ्यां मनोवैज्ञानिकाभ्यां षडशीत्युत्तर ऊनविंशशततमे वर्षे अयं सिद्धान्तः प्रतिपादितः। तो तत्र ट्रेस् इति पदार्थस्य यत् स्वरूपं तैः प्रत्यपादि, तत् संस्काररूपेण संवित्सु ये भावाः परिता भवन्ति, त एव भावाः तेन अनेन पदार्थेन, ट्रेस् पदार्थेन परामृष्टाः इति। अनन्तरं च कार्ल जुंग महोदयेन, यद्यपि कार्ल जुंगोऽयं फ्रायड महोदयस्य शिष्यो वर्तते, फ्रायड महोदयेन कामतत्त्वस्य प्रतिपादनं कृतम्। ईगो लिबिडो इति पदार्थैः तेन कामचेतना सर्वेषु परिव्याप्ता वर्तते, सर्वत्र अनुस्यूता वर्तते इति तेन प्रतिपादितं। किन्तु वैदिकैः ऋषिभिः यत् कामतत्त्वं प्रतिपादितं तत्तु अत्यन्तमेव उदात्तं तत्त्वं वर्तते। यतो हि आनन्दपरिवाहिनी धारा तस्मादेव निस्सरति, तस्मादेव सर्जना व्यापारः प्रभवति। सो कामयत् एकोऽहं बहुश्याम इति उपनिषदां ऋषयः कथयन्ति। यत् परमतत्त्वं प्रादुर्भूतं, परमात्मा यः आदौ सृष्टे प्रादुर्भूतः,
सोऽपि तस्य चेतनायामपि कामः आसीत्, सो अकामयत्। अतएव कामः तेन कृतः, यत् अहम् एकः आत्मानं बहुधा प्रकटीकरोमि इति कामः तत्र बीजत्वेन वर्तते। विश्वस्य सृष्टिरेव कामात् संजायते इति तत्र एतादृशं तत्त्वं तत्र वस्तुतः अस्यां परम्परायां प्रतिपादितं। गीतायां यदुक्तं कामेषु क्रोधेषु, तत्र तु केवलं मनोविकारः, तत्र तु दोषः वर्तते। षड् दोषाः ये रिपवः सन्ति तद्रूपेण कामस्तत्र गीतायां चर्चितः। किन्तु अस्माकं या वैदिकी परम्परा वर्तते तत्र कामः सृष्टेर्मूलं। भरतमुनेरपि इयं परम्परा वर्तते। यतोहि कामादृते किञ्चित् अन्यत् किञ्चिदपि न प्रवर्तते साहित्य संसारे, कलायाः संसारे। महाभारतेऽपि कामगीता वर्तते। काम एव तत्र मूलं वर्तते सर्वेषां व्यापाराणां। फ्रायड् महोदयस्यापि एतन् मतमासीत्, किन्तु विकाररूपेण प्रायशः तेन प्रतिपादनं कृतम् इति। यदि यौन इच्छा भवति, रमणेच्छा भवति, स्त्रियः पुमांसं प्रति, पुरुषस्य च स्त्रियं प्रति या रमणेच्छा भवति, तद्धियैव तेन कामस्य स्वरूपं प्रतिपादितम्। अत्यन्तमेव संकुचितं स्वरूपं कामस्य तत्र वर्तते। किन्तु कालजुङ्गः यः आसीत्, तस्यैव शिष्यः, तेन मनस्तत्त्वस्य प्रतिपादनं कृतं। तत्र तेन मनोव्यापाररूपेण इन्स्टिङ्क्ट् इति पदार्थः प्रतिपादितः, सेन्सेशन् इति पदार्थः प्रतिपादितः, इंट्यूशन इति पदार्थः तेन प्रतिपादितः, तथैव अनुभूतिः इति चत्वारि मनुष्य चेतनायाः रूपाणि तेन प्रतिपादितानि। इंट्यूशन, फीलिंग, सेन्सेशन एंड थिंकिंग। तत्र यः सर्जना व्यापारः भवति, तत्र आनन्दानुभूतिरपि भवति, उदात्त चेतना तत्र वर्तते इति कालजुङ्गः मन्यते। इयं कालजुङ्गस्य या विचारसरणिर्वर्तते सा मनाक् किञ्चित् स्पृशन्तीव विलोक्यते। अस्माकं रससिद्धान्तस्य या विचारधारा वर्तते। अतएव अभिनवगुप्तेन कथितं यत् संस्काररूपेण मनुष्यस्य चेतनायां या यः कामः वर्तते षष्ठेर्बीजं, तद्रूपेण वा रसः तिष्ठति। ये स्थायी भावाः सन्ति ते तत्रैव चेतनायां विश्रान्ताः सन्ति संस्काररूपेण। यदा कारणानि कार्याणि वा पुरतः आयान्ति तदा ते अभिव्यक्ताः जायन्ते, तदा तेषाम् अभिव्यक्तिर्जायते, अन्यथा तु ते अनभिव्यक्तदशायां तिष्ठन्ति इति। अभिनवगुप्तेन यः विमर्शः कृतः, तेन ह्यूमन् साइकोलॉजी, मनुष्यस्य मनस्तत्त्वस्य अत्यन्तमेव गूढम् अभिज्ञानं विधाय तेन अयं विचारः प्रकटीकृतः। अभिनवगुप्तात् प्राक् प्रायशः एतादृशः विचारः न वर्तते यत् संस्काररूपेण स्थायी भावाः मनुष्यचेतनायां विश्रान्ताः भवन्ति। भट्टनायकेन यद्यपि महान् विचारः कृतः, भुक्तिवादः, भावना भोगकृत्वं च व्यापारद्वयं तेन प्रतिपादितं, तत्रापि चेतनायां कथं व्यापारः भवति रसास्वादकाले इति तेन विचारः कृतः। किन्तु मनुष्यस्य चेतनायां संस्काराः भवन्ति, अन्तर्निगूहिताः भवन्ति, ते अभिव्यक्ताः जायन्ते। अत्र तेन तार्किकधिया स्थापितं यद् एते एव नव स्थायी भावाः, रतिः, आसश्च शोकश्च, क्रोधोत्साहो भयं तथा जुगुप्सा विस्मय क्षमा इति एते ये स्थायी भावाः प्रकीर्तिताः सन्ति, तेषामेव स्थायित्वं कथं, ते एव संस्कार रूपेण अनिशं सदैव चेतनायां तिष्ठन्ति इति कथं मन्येत। अभिनवगुप्तः कथयति यत् जातमात्र एव हि जन्तुः यद्भिः संविद्भिः परितो भवति। यतोहि यदा कस्मैचित् कार्याय असौ उत्साहं प्रकटीकरोति, तदा भवान उत्साहवान किमर्थं वर्तते, आप उत्साहित क्यों हैं, आपके भीतर उत्साह क्यों है इति एतादृशः प्रश्नः न भवति। किन्तु यदा ग्लानः भवति, श्रान्तः भवति, तदा किमर्थं ग्लानिरनुभूयते, किमर्थं शान्तिरनुभूयते इति प्रश्नः भवति। अतएव शान्तिः, निद्रा, तन्द्रा, आलस्यम् इत्येते भावाः आयान्ति च गच्छन्ति, उन्मज्जन्ति, निमज्जन्ति। किन्तु उत्साह, रतिः, क्रोधः, जुगुप्सा, विस्मयः, शमः इति ये स्थायी भावाः सन्ति, ते तु चेतनायां सदैव निमीलितास्तिष्ठन्ति। बालकस्य, जातमात्रस्य बालकस्य चेतनायामपि एते भावाः स्युः इति मनोवैज्ञानिकं तत्त्वं वर्तते। आधुनिकैरपि मनोवैज्ञानिकैः स्वीक्रियेत। फ्रायड महोदयेन तु लिबिडो इति पदार्थतया विकृतः कामः प्रतिपादितः, कुण्ठितः कामः तेन प्रतिपादितः।
अथवा केवलं सेक्स् रूपेण तेन प्रतिपादितः, किन्तु संस्कार रूपेण इमे ये स्थायी भावाः चेतनायां निगूहिताः तिष्ठन्ति ते काले काले रमणीयाम् अभिव्यक्तिं गृह्णन्ति। जातमात्रः बालकः मातरम् अन्विष्यति, मातुः कृते तस्य मनसि इच्छा भवति, रोदिति वा हसति वा। यदा मातुः दुग्धं पीतं तदा सन्तुष्टः, क्वचित् क्वचित् किल किञ्चितं करोति, किलकारीं निनादयति इति आनन्दं प्रकटीकरोति। तो तस्य रतिभावः यः वर्तते मातरं प्रति, रतिस्तु तत्र प्रेम्णा यानि यानि रूपाणि भवन्ति तानि रतिभावे विश्राम्यन्ति। स्थायी भावत्वेन वस्तुतः काव्यशास्त्रिभिः केवलं स्त्री-पुरुषयोर्मध्ये यः भावः वर्तते तस्यैव चर्चा कृता, किन्तु अत्यन्तमेव व्यापकोऽयं भावः वर्तते। तो बालकस्य चेतस्यपि यत् प्रेम भावः वर्तते, जातमात्रस्य बालकस्य चेतसि यद् आकर्षणं वर्तते मातुः कृते, तदपि संस्कार रूपेण वर्तते। मातरम् अन्विष्यति तदा अभिव्यक्तिस्तस्य जायते इति संस्कारस्य यत् प्रतिपादनं मनस्तत्त्वदृशा अभिनवगुप्तेन रस सिद्धांत विचारे स्वकीये विहितः। तत्र आधुनिक मनोविज्ञानेनापि तस्य सत्यापनं विधातुं शक्यते इति एकं मतम् अहम् अत्र उपस्थापयामि, अथवा एकः बिन्दुः मम प्रतिपाद्यस्य अत्र अहं समापयामि। अनन्तरं च या रसास्वादस्य प्रक्रिया वर्णिता आचार्यैः, तत्र लोल्लटस्य शङ्कुकस्य मते तु तथा मनोविज्ञानं न परामृष्टम्। अनुसंधान व्यापारस्य चर्चा लोल्लटेन कृता। गम्यगम उत्पाद्योत्पाद्यक भावः भवति, गम्यगमक भावः भवति, और अनन्तरं च प्रतीत्य प्रत्यायक भावः भवति इति तिस्रः दशः तेन प्रतिपादितः। तत्र अनुसंधान व्यापारेण तत्र सामाजिकेऽपि प्रतीयमानः भवति असौ रसः इति किमपि तेन कथितम्। अनुसंधानस्य या प्रक्रिया तेन प्रतिपादिता, तत्र मनुष्यस्य चेतनायाम् अनुसंधानं भवति। यः रसानुभूतिं करोति सः अनुसन्धत्ते यत् एते के सन्ति विभावादयः, कथम् अभिनयः एतेषां क्रियते इति एकीभावरूपम् अनुसन्धानं यदा असौ करोति तदा रसास्वादं लभते इति लोल्लटस्य मतं वर्तते। शङ्कुकेन अनुमितिसिद्धान्तः प्रतिपादितः, तत्रापि अनुमिति सिद्धान्ते मनोवैज्ञानिकी प्रक्रिया विश्रान्ता वर्तते। यतोहि यदा यदा अनुमितिः विधीयते तदा तदा बौद्धिकी प्रक्रिया यद्यपि भवति, किन्तु इयं विशिष्टा अनुमितिर्भवति। तत्र मनुष्यस्य चेतनायाम् अनुमान प्रक्रिया यथा घटते, यथा गम्यगमक भावसम्बन्धः स्थाप्यते मनुष्येण, तत्रापि मनोविज्ञान तत्त्वं वर्तते। भट्टनायकस्य मते अवश्यं समधिकतरं मनोवैज्ञानिक धिया परामर्शः विहितः, यतोहि तेन साधारणीकरण सिद्धान्तः भावना इति पदार्थेन भावनेति पदेन तेन प्रत्यपादितः। तेन कलानुभूतौ मनुष्यस्य चेतनायाः व्यापकं रूपं समुल्लसति इति भट्टनायकेन प्रतिपादितं, किन्तु अभिनवगुप्तेन तस्य भट्टनायकमतस्य यथा विस्तारः कृतः, एतावता केनापि संस्काररूपेण स्थायी भावः भवन्ति इति न निगदितं। तथैव साधारणीकरणस्य भावकत्वव्यापारस्यापि वस्तुतः यत् स्वरूपं तेन अभिनवगुप्तेन प्रतिपादितं तत्तु मनोविज्ञानदृशा विशिष्य प्रतिपादितं। यतोहि भट्टनायके तु काव्यस्य व्यापारद्वयं भवति, भावकत्वं च भोगकृत्वं च। तत्र काव्ये विश्राम्यति एतद् व्यापारद्वयम्। अभिनवगुप्तः कथयति यत् एतत्तु सरदयस्य चेतनायां भवति, अतएव तस्य चेतनायां मनस्तत्त्वदृशा अयं व्यापारः कथं प्रवर्तते इति विश्लेषणम् अभिनवगुप्तेन अत्र साधु विहितम्। यतोहि तदानीम् एते भावाः किं ममैवेते शत्रोरेवेते तटस्थस्यैवेते, अथवा न ममैवेते न शत्रोरेवेते न तटस्थस्यैवेते इति संबंध विशेष स्वीकार परिहार नियमानध्यवसायात् साधारण्येन प्रतीतैरभिव्यक्तः स्थायी। तो संस्कार रूपेण यह स्थायी भावः तत्र तिष्ठति। यदा विभावादीन् अवलोकयति
रंगमंचोपरि अथवा काव्ये यदा काव्यस्य भावनां कुर्वन् विभावादीन् अनुभवति तदा एते विभावाः के सन्ति मत्कृते एतैः मम कः सम्बन्धः इति परामर्शं करोति। एतैः मम कोऽपि सम्बन्धः तथा नास्ति। एते मम पिता पितरः मातरः भगिन्यः इत्यादि इत्यादयः न सन्ति। एते मम शत्रवोऽपि न सन्ति। एतैः अहं तटस्थोऽस्मि इत्यपि वक्तुं न शक्यते। तो एते मम सन्ति मम न सन्ति मम शत्रवः सन्ति इत्यपि वक्तुं न शक्यते। एते ममैव सन्ति शत्रवः सन्ति तटस्थोऽहम् एतेभ्यः इत्यपि वक्तुं न शक्यते। उभयथापि वक्तुं न शक्यते। तेन अनन्ता काचित् संवित् समुल्लसति। यतोहि सम्बन्धविशेषस्य स्वीकारे लौकिका भावाः भवन्ति, सम्बन्धविशेषस्य परिहारे लौकिका भावाः भवन्ति। यदा सम्बन्धविशेष स्वीकार परिहारौ न विनियुज्येते तदा तु अलौकिक कश्चन भावः चेतनायां समुन्मिषेत इति। एतादृशी प्रक्रिया प्रायशः आधुनिकैः मनोवैज्ञानिकैरपि न प्रतिपादिता। यतोहि कलानुभूतेः चर्चा मनोविज्ञानेऽपि क्रियते, काव्यानुभूतेः चर्चा तैरपि क्रियते, किन्तु इयं कलानुभूतिः काव्यानुभूतिः रसानुभूतिर्वा कथं सम्पद्यते मनुष्यस्य चेतनायां, कथं निगूढाः विचाराः संहिताः भवन्ति, समाहिताः भवन्ति अस्यां प्रक्रियायाम् इति मनस्तत्व विश्लेषण पुरस्सरम् अभिनवगुप्तेन अत्र निदर्शनं वा विहितम्। अतएव रसानुभूतेर्यत् प्रतिपादनं रससिद्धान्त परम्परायाम् अभिनवगुप्तेन विहितं तत्र मनोवैज्ञानिकं तत्त्वं तेन विशिष्य परामृष्टम्। उदाहरणपुरस्सरमपि साक्षात् कथं कश्चन मनुष्यः यदा रमणीयं काव्यं शृणोति, रमणीयं नाटकं वा अवलोकयति तदा इयं प्रक्रिया कथं घटते अस्माभिः सर्वैः प्रायशः अनुभूयते, किन्तु शब्दैः परिभाषितुं न शक्यते। शब्दैः तस्य एवं विश्लेषणं कर्तुम् अस्माभिः न शक्यते। यतोहि तत्र झटिति चित्तस्य विगलनं भवति। एतत् कथं सञ्जातम् इति वयं न ज्ञातुं प्रभवामः। तो एते ममैव सन्ति एते मम न सन्ति इत्यादिकं विचारं न कुर्मः यदा रमणीयं किमपि नाटकम् अवलोकयामः, किन्तु अवचेतने संस्कारेषु इयं प्रक्रिया घटते। तदानीं स्थायी भावाः रसत्वेन परिणमन्ति इति अभिनवगुप्तः प्रतिपादयति। सूक्ष्मदृशा यदि विलोक्यते तर्हि इयम् एतादृशी प्रक्रिया अवश्यं तत्र मनुष्यस्य चेतनायां घटते। अतएव चेतनायां यद् गुहितं स्तरं वर्तते तत्र इयं प्रक्रिया घटते। कालजुङ्गेनापि सबकान्शियस् तत्त्वस्य प्रतिपादनं विहितं। सबकान्शियस् अवचेतने मानसे यत्किमपि घटते तत् प्रत्यक्षम् अस्माभिः नावबुध्यते। तो तत्र मनसः अन्तर्निगूढेषु स्तरेषु इयं प्रक्रिया अवश्यं घटते, अवश्यं सम्पद्यते। अनन्तरं च उन्मेषः प्रकटीकरणं वा स्थायी भावानां भवति। ते च स्थायी भावाः रसत्वेन परिणताः जायन्ते। कालिदासस्य रम्याणि वीक्ष्य मधुरांश्च निशम्य शब्दान् पर्युत्सुकी भवति यत् सुखितोऽपि जन्तुः तच्चेतसा नून मबोधपूर्वं भावस्थिराणि जननान्तरसौहृदानि इति कालिदासेन यदुक्तं। रम्यं वस्तु वीक्ष्य, संसारेऽपि अत्यन्तमेव रमणीयं किमपि कला वैभव समन्वितं तत्त्वं यदि अवलोक्यते तदा अस्माकं चित्तं तत्र निमज्जितं जायते, आनन्देन संवलितं जायते। मधुरान् शब्दान् निशम्य, गीतस्य मधुरान् शब्दान् निशम्य, हंसपदिकायाः रमणीया गीतिः दुष्यन्तेन श्रुता। पंचमाङ्के अयं प्रसङ्गः शाकुन्तले आयाति। रम्याणि वीक्ष्य मधुरांश्च निशम्य शब्दान् पर्युत्सुकी भवति। तत्र पर्युत्सुकी भवनम् इति प्रक्रिया कालिदासेन विहिता। किञ्चित् चेतसि कौतुकं समुत्पद्यते। तो कथम् एतत् कौतुकं मम मनसि पर्युत्सुकी भावः अयं मम मनसि कस्य कृते अहम् उत्सुकः इति ज्ञातुं न शक्नोति। तो अबोधपूर्वं पर्युत्सुकी भवति यत् सुखितोऽपि जन्तु तच्चेतसा स्मरति नूनम् अबोधपूर्वं भावस्थिराणि जननान्तरसौहृदानि। अबोधपूर्वम् इयं प्रक्रिया घटते। बोधः तत्र चेतने मानसे न भवति। यत् कापि एतादृशी प्रक्रिया मदीये मानसे घटमाना वर्तते इति बोधः न भवति। अबोधपूर्वकम् अवचेतने मनसि यन् निगूढं
स्वरूपं वर्तते मनसः तत्र इयं प्रक्रिया घटिता भवति इति। कालिदासोऽपि महान् मनोवैज्ञानिकः वर्तते। कालिदासस्य साहित्यं मनोवैज्ञानिक सिद्धांत दृष्ट्या यदि अधीयेत तर्हि तेन महान्ति मनोवैज्ञानिक तत्त्वानि स्वकीये काव्ये नाट्ये च आविष्कृतानि। किन्तु अभिनवगुप्तेन अयं श्लोकः एतत् पद्यं तत्र रस सिद्धांत विचारे एव उदाहरणीकृतं। यद् यथा कालिदासेनापि वर्णितं यद् अबोधपूर्वं चेतसि चेतसः अंतःकोणेषु काचन एतादृशी प्रक्रिया घटते तत्र पर्युत्सुकी भवनं भवति। पर्युत्सुकी भवनं यद् भवति तत् अनिर्वचनीयं भवति। कस्य कृते अहम् उत्सुकः, एते विभवादयः मम के सन्ति, मम एते केपि न सन्ति इति किमपि निश्चेतुं न प्रभवति। तत्र इयम् एतादृशी प्रक्रिया घटते। भावस्थिराणि जननान्तर सौहृदानि स्मरति। पूर्वस्मिन् जन्मनि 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 पूर्व प्राक्तनेषु कालेषु यानि भावस्थिराणि सौहृदानि तेन अनुभूतानि ते जागरिताः भवन्ति। एते संस्कारस्य वर्णनं कृतं। जन्मजातः संस्कारः मनुष्यस्य अवचेतने विराजन्ते, तो ते उन्मीलन्ति। कथम एते उन्मीलन्ति इति ज्ञातुं न प्रभवति। अबोधपूर्वम् इयं प्रक्रिया भवति। एतादृशं रहस्यमयं स्वरूपं वर्तते। किमपि किमपि तत्र तथा घटितं वर्तते यस्य बोधः तथा कर्तुं न पार्यते। एते आधुनिकाः मनोवैज्ञानिकाः अपि स्वीकुर्वन्ति यत् अवचेतने मनसि यत् किमपि जायते तत्तु अस्माभिः साक्षात् अवबोद्धुं न शक्यते। किन्तु महत् साम्राज्यं तत्र वर्तते। मनुष्यस्य व्यक्तित्वस्य सर्वं तत्र विश्रान्तं वर्तते अवचेतने। अवचेतनेनैव मनुष्यः वस्तुतः परिचालितः भवति। अतएव चेतनायाः अतिमहत् रूपं तत्र निगूढितं वर्तते। तो चत्वारि वाक् परिमिता पदानि तानि विदुर्ये ब्राह्मणा मनीषिणः गुहा त्रीणि इंगितानि नेङ्गयन्ति। अत्रापि चेतनायाः मनुष्य चेतनायाः वर्णनं कृतं। तो एक एव स्तरः अस्माभिः ज्ञायते। त्रीणि चेतनायाः रूपाणि गुहायां निगूहिताः तिष्ठन्ति। ऋग्वेदेऽपि मनोविज्ञान तत्त्वं एवं विधैः सूक्तैः मन्त्रैर्वा वर्णितं वर्तते। अतएव इयं प्रक्रिया घटते। अनन्तरं च ये भावा उन्मिषन्ति व्यक्ति भवन्ति अनया प्रक्रिया ते साक्षात् ज्ञायन्ते, तेषाम् अनुभवः जायते। अनुभूयमाना स्थायी भावाः रसत्वेन परिणमन्ति इति तत्र प्रक्रिया प्रतिपादिता वर्तते। आधुनिके मनोविज्ञाने साइकोलिंग्विस्टिक्स इति नवीना शाखा इदानीं विकासं प्राप्नोति। मनोभाषिकी, भाषिकं मनोविज्ञानं वा मनोभाषिकी इति वा, तत्र भाषायाः अनुभवः कथं जायते अथवा काव्यस्यापि अनुभवः कथं जायते इति तैः विश्लेषणं क्रियते। यदा शब्दः श्रूयते तदा स्मृतौ किमपि जागरणं भवति, स्मृतौ किमपि स्फुरणं भवति इति प्रथमं चरणं तैः प्रतिपादितम्। अनन्तरं च शब्दाः स्पष्टाः यदा भवन्ति तेषाम् अर्थः यदा ज्ञायते, यथा अस्माकं रससिद्धान्त रसानुभूतिविचारे विभावादीनां ज्ञानं भवति। अयं दुष्यन्तः, इयं शकुन्तला वर्तते, तेषां शब्दानाम् अर्थः साक्षात् परामृश्यते इति द्वितीयं चरणं भवति। तृतीये चरणे वाक्यार्थविचारः भवति। अनन्तरं च सन्दर्भः ज्ञायते, यदत्र कीदृशी कथा वर्णिता। अनन्तरं च अनुभूतिर्जायते इति चत्वारि सोपानानि आधुनिके भाषा मनोविज्ञाने अथवा मनोविज्ञानभाषिकी या यः नवीनः विषयः विकसितः वर्तते तत्रापि प्रतिपादिता। तो काचन प्रक्रिया अस्माकम् अवचेतने तत्र घटमाना वर्तते इति तत्रापि तैः स्वीकृतम्। अनन्तरं च यत् पर्युत्सुकी भवनं यत् तत्र वर्णितं तत्र महानुभूतिः, अनिर्वचनीय अनुभूतिर्वर्तते। केवलम् उत्सुकता न भवति, सामान्य उत्सुकता न भवति। अतएव पर्युत्सुकी भवति इति शब्दः कालिदासेन, इति पदं कालिदासेन प्रयुक्त। इयं महाभावः वर्तते इति। ये केचन पंडिताः सन्ति आधुनिकाः, विद्यानिवासमिश्रादय, विशिष्य विद्यानिवासमिश्रवर्याः, तैः इयं यूनिवर्सल यर्निंग, इयं च वैश्विकी काचन अनुभूतिर्वर्तते। वैश्विकं पर्युत्सुकी भवनम् एतद् वर्तते। वैश्विकः उत्सुकतायाः भावः अयं वर्तते।
तत्र व्यक्तिविशेषस्य कृते पदार्थविशेषस्य कृते उत्सुकता न भवति। इयम् उत्सुकता अनन्तस्य कृते भवति। अनन्तस्य साम्राज्यम् अस्यां राराजते। इयं मनुष्यस्य अभीप्सां लक्ष्यीकरोति। एस्पिरेशन्स् यद् मनुष्यस्य चेतनायां वर्तते तल् लक्ष्यीकृत्य इयं पर्युत्सुकी भवन भावना तत्र जागर्ति। अतएव मनोवैज्ञानिकं स्वरूपमपि अस्यां मनुष्यस्य अन्तस्तत्त्वं यद् वर्तते चेतनायां तस्य तैः आचार्यैः प्राचीनैः आधुनिकैश्च परामृष्टम्। अन्यच्च अभिनवगुप्तेन रसानुभूतेः साक्षात्कार रूपिणी रसानुभूतिर्भवति तत्र अनुव्यवसायात्मकं ज्ञानं भवति। तो अनुव्यवसाय इति पदार्थः यः अभिनवगुप्तेन विचारितः वर्तते। यद्यपि मीमांसादर्शने न्यायदर्शने च अनुव्यवसायस्य प्रतिपादनं कृतं तत्रापि तैः बोधः कथं भवति। घटमहं कथं जानामि, घटज्ञानवान् अहम्, अथवा ज्ञातो मया घट इति ज्ञातता नाम कश्चन पदार्थः प्रादुर्भवति, अथवा घटज्ञानेन अवच्छिन्नं मम मनः वर्तते इति एतादृशी काचन प्रक्रिया भवति इति तत्रापि वाक्यार्थबोधे मनोवैज्ञानिकी प्रक्रिया विश्राम्यति। किन्तु अत्र अनुव्यवसायस्य प्रतिपादनं शैवदर्शनसम्मतं यत् आचार्येण अभिनवगुप्तेन विहितं तत्र शैवानुभूतिः विश्रान्ता वर्तते। सर्वं जगत् शिवमयं वर्तते। तो यत् अनुव्यवसायेन अनुभवति तत् शिवस्य अनुभवः जायते इति तैः प्रतिपादितम्। अनन्तरं च अनुव्यवसाय विशेष विषयी कार्यं नाट्यम्। यत्किमपि काव्यं वा नाट्यं वा रङ्गमञ्चे अवलोकयति तत् अनुव्यवसाय विशेष विषयी कार्यं भवति। तो अनुव्यवसाय विशेषः तत्र वर्तते, तो विशिष्टः अनुव्यवसायः तत्र भवति। इयम् अनुव्यवसाय प्रक्रिया अपि वस्तुतः भारतीयेषु दर्शनेषु वैदिकदर्शनेषु वर्णिता। अत्र आचार्येण शैवदर्शनसम्मतं तत्र स्वरूपं यत् प्रतिपादितं तत्र संविद्रूपता भवति अनुव्यवसायस्य। चैतन्यविश्रान्तिर्भवति अनुव्यवसायानन्तरं। चैतन्यविश्रान्तौ तत्र अनुभूतिर्जायते। एवं कविगतसाधारणीभूतसमिन्मूलश्च काव्यपुरःसरो नटव्यापारः इति तैः अभिनवभारत्यां प्रोक्तं यत् कवेश्चेतनायां कवेर्या संविद् वर्तते तेन काव्यं स्फुरति। और काव्यं यदा अभिनीयमानं भवति अथवा पठ्यमानं भवति अथवा नटः काव्यं नाट्यं वा अभिनयति तेन या अनुभूतिर्जायते पुनः तस्यानुभूतेः संविति एव विश्रान्तिर्भवति, संविद् रूपता एव भवति। तो सैव संवित् परमार्थतो रसः। तो सा संवित् कविचेतनायां या वर्तते सापि रसरूपिणी वर्तते। सहृदयस्य चेतनायां या संवित् विश्रान्ता काव्यानुभूति सहृदयस्य चेतनायां या विश्रान्ता भवति सा संविद् रूपिणी वर्तते। सैव च परमार्थतः रसः इति अभिनवगुप्तेन तत्र प्रतिपादितं। तो रसः चैतन्य स्वरूपः वर्तते इति तत्र अभिप्रायः अभिनवगुप्तस्य। रसः केवलं काव्ये एव न भवति, मंचे प्रदर्श्यमानेषु दृश्येष्वेव न भवति, तत्रापि रसः अनुस्यूतः। यतोहि भरतमुनिः कथयति यत् रसादृते न कश्चिदर्थः प्रवर्तते। रसं विना तु किमपि न भवति। नाट्ये अभिनीयमाने काव्ये पठ्यमाने वा रच्यमाने वा तो सर्वं रसस्यैव मूलं वर्तते। यथा एकस्मात् परमात्मनः जगतः सृष्टिर्भवति तथैव एकस्मात् रसः रसात् कामरूपः या रसः वर्तते, शिश्रक्षारूपः या रसः वर्तते, चेतनायां सर्जनस्य इच्छारूपः या वर्तते रसः। तस्मादेव सर्वं विजृम्भते, तस्या एव विवर्तभूतं सर्वं वर्तते काव्यजगत् इति अन्ततः तस्मिन्नेव रसे विश्रान्तिर्भवति इति अभिनवगुप्तेन प्रतिपादितम्। अनन्तरं च चेतनाया भूमिका यथा तैः विचारिता काव्यरचना प्रक्रियायां वा अनुभूति प्रक्रियायां वा सहृदयस्य अनुभूति प्रक्रियायां वा तत्र यादृशः विचारः प्रतिभा तत्त्वस्य आचार्यैः अस्माकं परम्परायां विहितः तादृशः विचारस्तु अन्यस्मिन् कस्मिंश्चित् देशे दर्शनपरम्परायां सौन्दर्यशास्त्रपरम्परायां न विहितः इति अहं मन्ये। एते पाश्चात्याः कथयन्ति यत् अस्माकं संस्कृतकाव्यशास्त्रे काव्य सर्जना प्रक्रियायाः विचारः न विहितः। पोएटिक् प्रोसेस् इत्यस्य
विचारः न विहितः, किन्तु प्रतिभातत्त्वस्य यः विमर्शः आचार्यैः कृतः तत्र प्रतिभायाः स्वरूपं तत्र मनोवैज्ञानिकी दार्शनिकी का प्रक्रिया प्रतिभायां भवति इति तत्र यथा तैः प्रतिपादिता। कारयित्री भावयित्री इति द्विधा प्रतिभा भवति। कारयित्री प्रतिभा रचनां कारयति, तस्या एव प्रवर्तते। प्रतिभा यदि भवति तर्हि सर्जनं कर्तुं शक्यते केनापि। भावयित्री प्रतिभा यदि भवति तर्हि अनुभूतिः कर्तुं शक्यते इति द्विविधा प्रतिभा प्रतिपादिता। प्रतिभायाः स्वरूपं यथा प्रतिपादितं तत्र चेतनायाः कानि कानि रूपाणि भवन्ति, यत् सर्वोच्चं रूपं वर्तते सा तद् रूपं तु प्रतिभा। तो प्रतिभा नवनवोन्मेषशालिनी, प्रज्ञा नवनवोन्मेषशालिनी प्रतिभा मता तदनुप्राणात् जीवत् वर्णना निपुणः कविः। तैव अनुप्राणितः कविः वर्णना निपुणः संजायते। या नवनवोन्मेषशालिनी प्रज्ञा वर्तते सैव प्रतिभा वर्तते। तस्य कर्म स्मृतं काव्यम् इति भट्टतोतं उद्धरति आचार्यः अभिनवगुप्तः स्वगुरुं। तो भट्टतोतेन तत्र चेतनायाः नाना स्तराणि भवन्ति। स्मृतिः, मतिः, बुद्धिः, प्रज्ञा इति प्रतिपादिता इति एतानि रूपाणि प्रतिपादितानि। तेषां किं तारतमिकवैशिष्ट्यम् इत्यपि तेन प्रतिपादितं। दुर्भाग्यतया तस्य ग्रन्थः न प्राप्यते। भट्टतोतस्य नाट्यशास्त्रव्याख्या न प्राप्यते। अभिनवगुप्तेन यानि यानि उद्धरणानि दत्तानि तेनैव तेभ्यः एव कीदृशः महान् मनोवैज्ञानिक सिद्धान्तैः विचारम् असौ करोति भट्टतोतः इति ज्ञातुं शक्यते। तो स्मृतिर्व्यतीत विषया मति रागामि गोचरा, बुद्धिस्तात्कालिकी प्रोक्ता, प्रज्ञा त्रैकालिकी मता इति चतुस्रीणामपि स्मृतिमति बुद्धि प्रज्ञानां स्वरूपं तेन प्रतिपादितं। तेषां विशेषः कीर्तिता, तेषां कथं विवेकः कर्तुं शक्यते परस्परम् इत्यपि प्रतिपादितं। व्यतीत विषया स्मृतिर्भवति इति तु स्पष्टमेव। आगामी गोचरा मतिर्भवति इति मनुष्यस्य चेतनायां किञ्चित् एतादृशं तत्त्वं वर्तते यत् भविष्ये किं भवति इति तस्य आभासः तत्र जायते। भविष्यदर्शनस्य तत्र बुद्धिर्जागरिता भवति। सर्वेषु तथा न भवति। ये साक्षात्कृतधर्माणः ऋषयः भवन्ति तेषु सविशेषं भवति। सामान्यजनेषु अपि क्वचित् क्वचित् भवति यत् भविष्ये किं भविष्यति, मम पुत्रः श्वः किं करिष्यति इति ते अनुमातुं शक्नुवन्ति। तो आगामी गोचरं यत् आगामिनस्य विषयस्य गोचरम् आगामिनं विषयं यत् या करोति सा मतिर्भवति। और तात्कालिकी या चेतना वर्तते, तत्कालं मया एतत् करणीयं, सा बुद्धिर्भवति। त्रैकालिकी प्रज्ञा भवति। भूते भविष्ये वर्तमाने इति तृतीयेऽपि काले या प्रभवति सा प्रज्ञा भवति। सैव प्रज्ञा यदा नवनवोन्मेषशालिनी भवेत्, तत्र स्फुरणं भवति नवीनकल्पनानां, तदा सा प्रतिभा भवति। तो मनुष्यस्य चेतनाया इमानि रूपाणि सन्ति। अत्र मनोविज्ञानं तैः प्रतिपादितं। यदि स्मृति, मति, बुद्धि, प्रज्ञा, प्रतिभा इति पञ्चरूपाणि प्रतिपादितानि, परस्परं तेषां विशेषाः एतैः कीर्तिताः। अत्र भावयित्री प्रतिभायाः अपि तथैव स्वरूपं प्रतिपादितं। सरलस्य चेतनायामपि स्मृतिर्भवति, मतिर्भवति, बुद्धिर्भवति, प्रज्ञापि भवति। काव्यानुभूति काले स्मृतिरपि प्रभवति, मतिरपि प्रभवति, बुद्धिरपि प्रभवति, प्रज्ञा अपि तत्र समुन्मिषति। अनन्तरं च भावयित्री प्रतिभया असौ काव्यार्थम् अनुभूति विषयं करोति। अतएव इयं प्रक्रिया तत्र विपरीतक्रमेण तत्र घटेत, किन्तु सैव प्रक्रिया घटति। कवे अभिव्यक्ति दशायां तत्रापि स्मृतिः, मतिः, बुद्धिः, प्रज्ञा भवन्ति। अनन्तरं च प्रतिभा समुन्मीलति। प्रतिभा नवनव सर्जनं करोति, काव्यं तेन विरच्यते। भावयित्री दशायां भावयित्री प्रतिभायां यदा सरदयः काव्यानुभूतिं करोति तदापि विभावादीन् विलोक्य किञ्चित् स्मरणमपि भवति, परिचयं करोति, जानाति, विवेकं करोति। आगामी काले किं भविष्यति, दुष्यन्तः किं कुर्यात् इत्यपि विचारं क्वचित् क्वचित् करोति, बुद्धेः अपि प्रयोगं करोति। अनन्तरं च भावनं करोति भावयित्री प्रतिभया इति मनोवैज्ञानिकी प्रक्रिया उभयत्र काव्यनिर्माणकाले, नटस्य अभिनयकाले
अनन्तरं च हृदयस्य अनुभवकाले इयं प्रक्रिया घटते इति द्वितीया बिन्दुः मया प्रतिपादितः। मनोवैज्ञानिकं यत् तत्त्वं वर्तते अस्माकं प्रतिभायाः परामर्शे आचार्याणाम्, अनन्तरं च आधुनिकं यद् मनोविज्ञानं वर्तते तत्र यथा यथा मनुष्यस्य अनुभूतीनां वर्णनं कृतम्, अस्माकम् आचार्यैर्यद् काव्यानुभूतीनां मनुष्यस्य अनुभूतीनां वर्णनं कृतं, तत्र कः विशेषः? तत्र अयं विशेषः वर्तते यत् तत्र पुरुषार्थप्रयोजकत्वम् आचार्यैः स्वीकृतम्। यानि यानि काव्यानि भवन्ति, नाट्यानि भवन्ति अथवा या यः कला भवन्ति, तत्र सर्वत्र पुरुषार्थप्रेरकत्वं भवेत्। अतएव रसस्यापि तेषां विचारे विमर्शे अनिवार्यतया अनुबन्धः अयं वर्तते यत् सर्वे रसाः पुरुषार्थबुद्धिं जनयन्ति। अयं पक्षः प्रायशः न परामृश्यते। अस्माभिः महाविद्यालयेषु पाठ्यक्रमेषु रसस्य यथा स्वरूपं प्रतिपाद्यते, तत्र लोल्लटस्य एतत् कथनं, शङ्कुकस्य एतत् कथनं, भट्टनायकस्य एतत् कथनं, अभिनवगुप्तस्य एतत् कथनम् इति मतानि परामृश्यन्ते। अयम् उत्पत्तिवादः, अयम् आरोपवादः, अनुमितिवादः, भुक्तिवादः, अभिव्यक्तिवादः इति तत्र अध्याप्यते। किन्तु भरतमुनिना यत् अत्यन्तमेव महत्त्वपूर्णः विचारः प्रतिपादितः, यत् चत्वारः मूलरसाः सन्ति। अष्टरसेष्वपि चत्वारो रसाः मूलरसाः सन्ति। शृङ्गारः, वीरः, रौद्रः, बीभत्सः इति चत्वारः मूलरसाः। ते चत्वारो रसाः चतुर्भिः पुरुषार्थैः अनुशक्ताः सन्ति। शृङ्गारस्य सम्बन्धः कामेन भवति, वीरस्य सम्बन्धः धर्मपुरुषार्थेन भवति, रौद्ररसस्य सम्बन्धः अर्थपुरुषार्थेन, बीभत्सरसस्य सम्बन्धः मोक्षपुरुषार्थेन। अभिनवगुप्तः अत्र अत्यन्तमेव मनोवैज्ञानिकदृष्ट्या प्रतिपादयति। कामस्य शृङ्गारस्य सम्बन्धः, शृङ्गाररसस्य सम्बन्धः तु कामपुरुषार्थेन भवेत्, किन्तु वीररसस्य सम्बन्धः धर्मपुरुषार्थेन कथं? तो दानवीर, दयावीर, धर्मवीर, युद्धवीर इति चत्वारः भेदाः आचार्यैः वीररसस्य प्रतिपादिताः, भरतमुनिना त्रयः भेदाः प्रतिपादिताः। यत्र धर्मस्य वर्णनं कृतं, धर्मवीरस्य यदा अभिव्यक्तिर्जायते, धर्मपुरुषार्थस्य गते प्रवृत्तिः तत्र सर्वेषु जायेते एव। युद्धस्यापि यदा यदा वर्णनं वीररसे भवति, तदा केवलं युद्धवर्णनेन रोमाञ्चिता भवेयुः, कौतुककीलिता भवेयुः पाठकाः दर्शकाः वा इति तत्र भावः न भवति। अन्यायस्य निवारणाय, धर्मस्य रक्षायै युद्धं क्रियते। अतएव धर्मरक्षायाः भावः तत्र अवश्यं भवति। अतएव यत्र यत्र वीरो रसः अभिव्यक्तिं याति, तत्र तत्र धर्मपुरुषार्थस्य कृते प्रेरणा अवश्यमेव भवेदेव, अन्यथा रसः न स्यात्। यदि केवलं चित्तरञ्जनं भवति, एंटरटेनमेंट मात्रं केवलं यदि भवति, तर्हि तदा रसानुभूतिर्न स्यात्, केवलं एंटरटेनमेंट मात्रं स्यात्। अतएव रसानुभूतौ आधुनिके सिनेमादिषु, आधुनिकनाटकेषु वा यादृशी अनुभूतिः वर्ण्यते, तत्र अयं विशेषः भवति यत् अस्माकं यः रससिद्धान्तः भरतमुनिना प्रतिपादितः, तत् पुरुषार्थस्य कृते मोटिवेशन् अवश्यं भवेत्। पुरुषार्थ प्रेरयित्री भावना तत्र सहृदयेन स्वकीये चेतसि स्वीक्रियते। यदा नाट्यं समाप्यते, काव्यस्य पाठोऽपि समाप्यते, तदानीमपि संस्काररूपेण पुरुषार्थप्रवृत्तिः तस्य चेतसि तिष्ठति। अभिनवगुप्तेन विस्तरशः एतत् प्रतिपादितम्। अतएव सर्वं यज्ञरूपं वर्तते। यथा यजमानः सङ्कल्पं विधाय यज्ञं सम्पादयति, याजकस्य सङ्कल्पं विधाय तत्र यज्ञं कुरुते, तथैव ये प्रेक्षकाः सन्ति ते एवं विधं सङ्कल्पं विधायैव नाट्यावलोकनं कुर्वन्ति, यद् अनेन कश्चन अपूर्वः तादृशः अनुभवः मया प्राप्येत, येन मम चेतना विकसिता भविष्यति इति तेन प्रक्रिया काचन वर्णिता। तो तेन अहं समधिकतरं उदात्त भूमिम् आरोहामि इति काचन भावना प्रेक्षकस्य चेतसि भवति। अतएव जुंग महोदयेन, फ्रायड महोदयेन या मनोवैज्ञानिकी प्रक्रिया प्रतिपादिता, काव्यानुभूतिरपि तैः परामृष्टा, सर्वत्र सेक्स पदार्थः निहितः भवति इति ते फ्रायड महोदया कथयन्ति। अत्र या मनोवैज्ञानिकी प्रक्रिया प्रतिपादिता, सापि यथार्थभूता एव वर्तते, किन्तु तत्र पुरुषार्थ प्रयोजकत्वं रसानुभूतेः चरितार्थी कृतम्।
इयम् अस्माकं परम्परा वर्तते। तो कालिदासस्य अभिज्ञानशाकुन्तलं भवभूतेः उत्तररामचरितं यदा मञ्चे विलोक्यते, यदि भरतमुनि भरतमुनेः यः सिद्धान्तः वर्तते, अभिनयप्रणाली या वर्तते, तदनुसृत्य यदि अभिनयः क्रियते तर्हि अवश्यं नाट्ये नाट्ये समाप्ते कश्चन अत्यन्तमेव उदात्ता भावना अस्माकं चेतसि जागरिता स्यात्। पुरुषार्थस्य कृते प्रेरणा तत्र विलसेत्। तत्र प्रेम्णा एतादृशम् उज्ज्वलं स्वरूपं भवति। तपसा प्रेम्णा एतादृशी तत्र शुद्धीकर्तुं शक्यते। इत्येते भावा अस्माकं चेतसि अविज्ञातरूपेण सङ्क्रान्ता भवन्ति। ते अस्माकं सहयात्रिणो भवन्ति, सहयातारः ते भावाः भवन्ति इति। इयमपि मनोवैज्ञानिकी एव प्रक्रिया वर्तते, किन्तु अत्र उदात्ततत्त्वस्य परामर्शः रसानुभूतिप्रक्रियायाम् अस्माकम् आचार्यैः क्रियते इति तृतीयः बिन्दुः मया प्रतिपादितः। अनन्तरं च 10 निमेषेषु समापयामि। वाचा यत् स्वरूपम् अस्माकं परम्परायां प्रतिपादितं और अनुभूतेः वाचः कः सम्बन्धः इति यत् प्रतिपादितं, तो परा पश्यन्ति मध्यमा वैखरी इति 4 रूपाणि वाचः अस्माकं व्याकरणदर्शने प्रतिपादितानि। भर्तृहरिणा पश्यन्ति मध्यमा वैखरी इति 3 रूपाणि स्वीकृतानि, किन्तु परा तत्र तेन पश्यन्त्या एव रूपविशेषः परा वर्तते इति संकेतः कृतः। अभिनवगुप्तेन वाचा एते तु चेतनाया एतानि तु चेतनाया रूपाणि सन्ति। वैखरी या वर्तते सा अस्माभिः अनुभूयते, किन्तु परा पश्यन्ति मध्यमा इति या प्रक्रिया वर्तते सा तु मनुष्यस्य चेतनायां घटमाना भवति। तो परायाः यत् रूपं वर्तते तत्तु अत्यन्तमेव सूक्ष्मं वर्तते। पश्यन्त्यां किञ्चित् किञ्चित् अयं विचारः वर्तते इति अनुभवति, मध्यमायां विचारः अयं वर्तते, शब्दाः एते वर्तन्ते इति शब्दस्य विचारस्य च पृथक् पृथक् अनुभूतिर्जायते। अनन्तरं च श्रूयमाणैः शब्दैः तेषाम् अभिव्यक्तिं करोति इति 4 स्तराणि भवन्ति। 3 तत्र चेतनायां निहिताः भवन्ति, चेतनायां तत्र तेषां परिणतयः भवन्ति। 4 वाक्परिमितापदानि तानि विदुर्ब्राह्मणाय मनीषिणः गुहा 3 इंगिता नेङ्गयन्ति। तो गुहा वर्तते मनुष्यस्य या निगूढा चेतना वर्तते, तत्रापि सबकॉन्शियस चेतनायाः तैः परामर्शः वैदिकैः ऋषिभिः विहितः। तो अभिनवगुप्तस्य अयम् अभिप्रायः वर्तते। तेन भर्तृहरेः व्याकरणदर्शनम् उपादाय या काव्यनिर्माण प्रक्रिया और काव्यानुभूति प्रक्रिया, रसानुभूति प्रक्रिया इति एतयोरपि कथं सामञ्जस्यं यद् व्याकरणदर्शनं वर्तते, 4 रूपाणि यत्र वाचः प्रतिपादितानि, तेन कथं सामञ्जस्यम् अनयोः प्रक्रिययोः घटते इति तेन विस्तरशः ध्वन्यालोकलोचने अभिनवभारत्यां च प्रतिपादितम्। 4 उद्योताः सन्ति ध्वन्यालोके। प्रत्येकम् उद्योते अभिनवगुप्तस्य यद् मङ्गलाचरणं समापन पद्यं चेद् वर्तते, तत्र तेन वाचः चतुर्णामपि रूपाणां चर्चा कृता वर्तते। तो यदा ध्वनि विजृम्भते तदा परा पश्यन्ति मध्यमा वैखरीणां तत्र प्रक्रिया अंतर्निहिता भवति इति अभिनवगुप्तः तत्र विवेचनं करोति। शैवदर्शनसम्मतं मनोवैज्ञानिकं तत्त्वमपि परा पश्यन्ति मध्यमा वैखरीणाम् असौ प्रतिपादयति। यत् पश्यन्त्याः सम्बन्धः इच्छा शक्त्या वर्तते। मध्यमायाः वाचः सम्बन्धः ज्ञानशक्त्या वर्तते और वैखर्याः वाचः सम्बन्धः क्रियाशक्त्या वर्तते। तो इच्छा ज्ञानं क्रिया चेति 3 तत्त्वानि सृष्टौ भवन्ति। शिवः सदाशिवः यदा विश्वं सृजति तदा इच्छा ज्ञान क्रिया इति 3 तत्त्वानि तत्र विनियुज्यन्ते। तस्य संविधि स्पन्दः भवति। तो स्पन्देन इच्छा ज्ञान क्रियाणां विनियोगं विधाय असौ जगत् रचयति। एवमेव कविरपि प्रजापतिभूतः वर्तते। सोऽपि यथा प्रजापतिः जगत् सृष्टिं करोति तथैव काव्यसृष्टिम् असौ करोति। तो तत्रापि इच्छाशक्तिः, ज्ञानशक्तिः, क्रियाशक्तिश्च विनियुक्ताः भवन्ति। इच्छा ज्ञान क्रियाशक्तिषु परा पश्यन्ति मध्यमा वैखरीणां कथं विनियोगः भवति इति अभिनवगुप्तः प्रतिपादयति। इयं सर्वा प्रक्रिया मनोवैज्ञानिकी प्रक्रिया वस्तुतः वर्तते इति। कथं तत्र चेतनायां
दशा भवन्ति इत्यपि अभिनवगुप्तेन ताः दशाः प्रतिपादिताः। उन्मीलनम् उल्लासः स्फुटतापत्तिः स्फुटीकृतार्थवैचित्र्य बहिःप्रसरः इति चतस्रः दशाः तत्र भवन्ति। यदा परा पश्यन्ति मध्यमा वैखरीणां वाणीनां तत्र स्तराणि क्रमशः आरुह्यन्ते तदा परादशायां किञ्चित् उन्मीलनं तत्र इच्छाशक्तिर्भवति अनन्तरम् उल्लासः तत्र मध्यमादशायां पश्यन्ति दशायाम् अनन्तरं च स्फुटतापत्तिः मध्यमादशायां वैखरीदशायां स्फुटीकृतार्थवैचित्र्य बहिःप्रसरः इति चतस्रः दशाः तत्र भवन्ति। एतेषाम् अनुभवस्तु अस्माभिरपि कर्तुं शक्यते। यदा वयं काव्यानि रचयामः अथवा काव्यानि यदा अनुभवामः तदा किञ्चित् उन्मीलितं भवति, उल्लासः भवति, स्फुटतापत्तिर्जायते, अनन्तरं च साक्षात् अस्माभिः सर्वम् अनुभूयते इति अनुभूते स्तरे रचनायाः स्तरे च एतेषां वाचः चतुर्णामपि रूपाणां विनियोगः इच्छाज्ञानक्रियाशक्तीनां च विनियोगः अनन्तरं च उन्मीलन उल्लास स्फुटतापत्ति स्फुटीकृतार्थवैचित्र्य बहिःप्रसराणां तत्र विनियोगः इति कालिदासेन तत्र प्रतिपादनं विहितं वर्तते। विशिष्य अहं प्रत्ययमर्षः इति पदार्थः अभिनवगुप्तेन स्व दर्शन ग्रन्थेषु प्रतिपादितः। तन्त्रालोके च इयं प्रक्रिया कलानुभूतौ अपि तथैव स्यात् इति तेन प्रतिपादितम्। यतो हि शिवः यदा विश्वं सृजति तदा विमर्श दशायाम् असौ अहं प्रत्ययमर्ष भूमिकायां तिष्ठति। इयम् अहं प्रत्ययमर्ष दशा एव परावाक् वर्तते, इयं प्रतिभारूपिणी वर्तते। तेन विमर्शः संजायते, तेन जगत् रच्यते, कवेरपि चेतनायाम् इयं प्रक्रिया घटति इति तत्र परामर्शः क्रियते। अतएव निगूढाः तत्र संकेताः वस्तुतः मनोविज्ञानस्य आचार्यस्य प्रतिपादने वर्तन्ते। महानयं विषयः वर्तते। विशिष्य तत्र काव्यास्यात्मा स एवार्थस्तथा चादि कवेः पुरा क्रौञ्चद्वन्द्ववियोगोत्थः शोकश्लोकत्वमागतः इति या पंचमी कारिका ध्वन्यालोके प्रथमोद्योते वर्तते। तस्य व्याख्यानं स्वयं आनन्दवर्धनेन अभिनवगुप्तेन च यथा कृतः। तत्र कथं काव्यनिर्माणकाले रसः कृतिं प्राप्नोति, यः शोकः जायते, किमपि जगत्यपि तादृशं करुणदृश्यं विलोक्य शोकः कवेः चेतसि जायते, किन्तु व्यक्तिगतः शोकः न भवति, कस्यचित् व्यक्तिविशेषस्य शोकः न भवति, न तु मुनेः शोक इति मन्तव्यम्। अन्यथा तादृशेन दुःखेन सोऽपि दुःखितः स्यात्, रचनां न कुर्यात्। तो कविः यैः भावैः उद्वेलितो भवति, ते भावाः तस्य व्यक्तिगताः भावाः न भवन्ति, ते तस्य सार्वजनीनाः भावाः भवन्ति। तो सर्वेषां दुःखमेव मम दुःखं वर्तते, सर्वेषां सुखमेव मम सुखं वर्तते इति धिया सुखानुभूतिः दुःखानुभूतिः कवेर्मानसे भवति। तदानीमेव रचनां कर्तुं शक्नुयात्। तो रसस्य इयं परिणतिः कवेर्मानसे या भवति तत्रापि साधारणीकरणं भवति, तत्रापि व्यक्तिविशेषस्य अनुभूतिर्न भवति इति विस्तरशः उद्धरणं तु वर्तते, तन्न पठामि। अत्यन्तमेव सूक्ष्मं विश्लेषणम् अभिनवगुप्तेन तत्र विहितं वर्तते। अनन्तरं च प्रायशः 7 निमेषेषु अन्तिमा यः प्रसङ्गः वर्तते, रसविघ्नानां यत् प्रतिपादनम् अभिनवगुप्तेन विहितं, तादृशं प्रतिपादनमपि अन्यत्र कुत्रापि न लभ्यते। रसानुभूतौ ये विघ्नाः भवन्ति, 7 विघ्नानां प्रतिपादनम् अभिनवगुप्तेन विहितं वर्तते। तत्र सर्वा या प्रक्रिया वर्तते सा मनोवैज्ञानिकी प्रक्रिया वर्तते। सरदयः साधारणीकरण प्रक्रियायामपि एते बाधकाः भवन्ति रसविघ्नाः, किन्तु चेतनायाम् एते भावाः समुदिताः भवन्ति। यद् संभावना विरहः यथा भवति, कलानुभूतेः विभवादीनां वा या सामग्री वर्तते कलानुभूतौ, तस्याः सम्यक् प्रत्ययः न भवति, तदा संभावना विरयः भवति, सम्यक् भावनां कर्तुं न शक्नोति। यद् अयं दुष्यन्तः कः वर्तते, किमर्थम् अयं वनं गच्छति इति न बोद्धुं प्रभवति, तर्हि संभावना विरहः जायते। बालकः यः भवति तस्य स्पष्टं न भवति, किमर्थम् अयं राजा मृगयां करोति इति प्रश्नं कुर्यात्, अतएव असौ रसानुभूतिं कर्तुं न शक्नुयात्।
मुहुर्मुहुः प्रसङ्गः कः वर्तते इति ज्ञानं तस्य न भवति। तो प्रेक्षकः केवलं प्रश्नानेव करोति यद् एतत् सम्भवितुम् अर्हति वा न वा, हनुमान् अब्धिं तर्तुं शक्नोति वा न वा इत्येव प्रश्नान् यदि करोति एतत् कथं सम्भवति तर्हि सम्भावनाविरहः जायते इति तेन बाधा भवति। इयमपि मनोवैज्ञानिकी एव प्रक्रिया वर्तते। शङ्काः जागरिताः भवन्ति, सन्देहाः भवन्ति, तेन सम्भावना नैव अस्माकं प्रत्यये आगच्छति इति बाधा भवति। देशकालविशेषावेशः इति द्वितीयः विघ्नः वर्तते। स्वकीये दिक्काले एव सीमितः वर्तते, तर्हि उभयदेशकालत्यागो न भवति। नटस्यापि स्वदिक्कालत्यागः भवति, प्रेक्षकस्यापि स्वदिक्कालत्यागः भवति। तो हम अमुक अमुक शर्मा अमुके काले अहं नाटकम् अवलोकयामि इति या व्यक्तिविशेषस्य दिक्कालविशेषस्य बोधः वर्तते सः सर्वः विगलति। तो देशकालविशेषावेशो यावन्न विगलति तावत् रसदशायां न गच्छति। तो एमपि अन्तश्चेतसि मनसि घटमाना प्रक्रिया भवति यत् क्वचित् देशकालविशेषावेशेन सीमिता भवति, देशकालविशेषावेशबन्धनं त्रुट्यति, तेन च रसदशायाः आरोहणं करोति इति द्वितीयस्य विघ्नस्य प्रतिपादनम् अत्र विहितं। निजसुखादि विवशी भावः इति तृतीयः विघ्नः वर्तते। स्वकीयेनैव सुखेन अत्र विवशः वर्तते। स्व व्यक्तिगते सुखे दुःखे च सीमितः वर्तते। किञ्चित् प्रणयदृश्यं वर्तते, शकुन्तला दुष्यन्तस्य शकुन्तलया प्रेम प्रसङ्गः वर्तते, स्वकीयामेव प्रेमिकां स्मारं विस्मारं सुखी भवति, तदानीं रसानुभूतिर्न जायेत। स्वकीयप्रेमिकायाः स्मरणं विधाय वैयक्तिकं सुखं लभेत किन्तु रसानुभूतिं न प्राप्नुयात् इति निज सुखादिविवशी भावेनापि बाधितो भवति रसास्वादः। प्रतीत्युपाय वैकल्यः, रसप्रतीत्याः ये उपाया रसप्रतीतेः ये उपायाः सन्ति तत्र कवेः नाटकस्य वा प्रमादवशात् किञ्चित् अपूर्णता वर्तते, तदानीमपि रसानुभूतिर्न जाय न पर्याप्तम् अलं न स्यात्, किञ्चित् तत्र न्यूनता वर्तते। तेन तत्र सरदस्य चेतनायां विश्रान्तिर्न भवति इति चतुर्थः विघ्नः भवति। स्फुटत्वाभावः, रसानुभूते या सामग्री वर्तते तत्र स्पष्टता न भवति यत् विभावः कः, अनुभावः कः, संचारी भावः कः इति स्फुटता एतेषां यावत् न भवति तावत् रसानुभूतिः कथं स्यात् इति। पञ्चमः विघ्नः अप्रधानता, येषां विभावादीनां प्रधानता भवितुं अर्हति तेषां प्रधानता न वर्तते। ये अप्रधानाः सन्ति, गौणपात्राणि यानि सन्ति तेषामेव चरित्रं वर्णितं वर्तते। रामायणनाटकं विधीयते किन्तु तत्र कस्याश्चन चेट्या मन्थरायाः एव केवलं चरित्रं वर्ण्यते, तर्हि तत्र रसानुभूतिर्न स्यात्। यथार्थवादिशैल्या आधुनिकेषु नाटकेषु एवं क्रियते यत् मन्थरायाः एव केवलं सर्वं चित्रितं, रामः तत्र यः नायकः वर्तते तस्य उदात्तं भव्यं स्वरूपं न चित्रितं। यथार्थवाददृष्ट्या मन्त्रः यद्यत् कथयति तत् चित्रितं, तेन चित्तं रञ्जितं स्यात्, तेन मनोरञ्जनं स्यात्, किन्तु रसानुभूतिर्न स्यात्। अप्रधानस्य पात्रस्यैव केवलं यदि जीवनं निरूप्यते तदापि विघ्नः स्यात्। संशययोगः इति सप्तमः विघ्नः वर्तते। तो रसानुभूतेर्या सामग्री वर्तते तत्र सन्दिहानो वर्तते प्रेक्षकः, यद् इयं सत्या वर्तते वा न वा, कीदृशी इयं सामग्री वर्तते इति तस्य सन्देहनिराकरणं न भवति यावत् तावत् रसानुभूतिः कथं स्यात् इति तत्र उपायवैकल्यं तत्र स्यात्। अत एव नाना प्रसङ्गेषु रसानुभूतेः स्वरूपं यथा चित्रितं वर्तते आचार्यैः तत्र मनुष्यस्य मनोविज्ञानतत्त्वं तैः सम्यक् निरूपितम् इति वयं वक्तुं शक्नुमः। अत्रैव अहं विरमामि। सर्वेभ्यो भूयो भूयो धन्यवादाः। नमो नमः। ऐसे नहीं।